श्रीमन्नारायणीयं मुदल् दशकं भगवद्वैभवं सान्द्रानन्दारागं सान्द्रानन्दावबोधात्मकम् अनुपमिदं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं तृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्बाधि साक्षात् गुरुभवनपुरे हन्दभाग्यं जनानाम् एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धे यदन्यते तन्वा वाचादिया वा भजति बदजनः श्रुत्रदैवस्फुटेयम् एदेतावद्वयं तु स्थिरधरमनसा विश्वपीडाबहत्यै निःशेषात्मानमेनं गुरुभवनपुराधीशमेवाश्रयामः सत्वं यत्तत्पराभ्यामपरिकलनदो निर्मलं तेन तावद् बोधैर्बोधेन्द्रियैस्तेव बुरुधि बहुशः श्रूयते व्यासवाक्यम् तत्त्वच्छत्वात्यदच्छादिद परसुखचिद्गर्भनिर्भासरूपं तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्बे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लेनानेकमुक्तावलिसुभगदमे निर्मलब्रह्मसिन्धौ कल्लोलोल्लासतुल्यं खलु विमलधरं सत्त्वमागुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचस्त्वत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमजभजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पाभिकल्पादिकाले तस्याः संशुद्धमंशं कमभिदमधिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा ददासि स्वमहिमविभवाकुण्डवैकुण्ठरूपं तत्ते प्रत्यग्रधाराधरललितकलायावळीकेलिकारं लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारं लक्ष्मीनिःशङ्गलीलानिलयनममृतस्यन्दसन्तोहमन्तः सिञ्चत्सञ्चिन्तकानां वपुरनुकलये मारुदागारनाथ कष्टादे सृष्टिश्रेष्ठा बहुधरभवकेदावहा जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मद्याभिजाने नोऽसे जीवा कथं वा मधुरधरमिदं त्वत्त्वभुश्चित्रसार्द्रं नेत्रैः श्रोत्रैः च पीत्वा परमरससुधाम्बोधिपूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनप्यर्थितानपि अर्थान् कामानजस्रं वितरति परमानन्दसान्द्रां गतिं च इत्थं निःशेषलभ्यो निरवधिकफलपारिजातो हरे त्वं क्षुद्रं तं चक्रवाडी द्रममपि लषति व्यर्थमर्तिव्रजोऽयम् कारुण्यात् काममन्यं ददति खलु परे स्वात्मतस्त्वं विशेषात् ऐश्वर्याधीशदेन्ये जगति परजने स्वात्मनोऽभीश्वरस्त्वं त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्पीदभाग्याः त्वं चात्मा रामये वेत्यतुलगुणगणाधारशौरे नमस्ते ऐश्वर्यं शङ्करादीश्वरविनियमनं विश्वतेजोहराणां तेजस्संहारि वीर्यं विबलमभियशो निःस्पृगैश्चोपगीतम् अङ्गासङ्गा सदा श्रीरखिलविदसि न क्वापि ते सङ्गवार्ता तत्त्वादागारवासिन्मुरहर भगवच्छब्दमुख्याश्रयोऽसि श्रीहरे नमः।